प्रिय शिक्षार्थिन, डॉक्टर रामनारायण मीना इत्याभिधेयो अहम राष्ट्रीय मुक्त विद्यालय शिक्षा संस्थान से शैक्षिक विभागे सहायक निदेशक इति दायित्व निर्वहन कुर्वणमस्मि। उच्चतर माध्यमिक स्तर से संस्कृत पाठ्यक्रम अधिकृत्य अत्र भवतां समक्षे किंचित वक्तुं कामोऽस्मि। संस्कृतं नाम विश्वस्य प्राचीनतमा भाषा। एषा भाषा अधिकांश भारतीय भाषाणां यूरोपीय भाषाणां च जननी रूपेण अथवा संपोषिका रूपेण विराजते। एषा ननु मूल स्रोत इव भारतीय संस्कृतेः धर्मस्य, दर्शनस्य, आध्यात्मिक ज्ञानस्य, इतिहासस्य, पुराणानां, भूगोलस्य, राजनीतेः अपि च विज्ञानस्य। संस्कृतभाषा नवीन शब्दानां निर्माणार्थम् अपूर्वां क्षमतां धारयति, यस्य उपयोगः अन्यः भी भारतीय भाषा भी अपि क्रियते। राष्ट्रीय भावनात्मक एकियाय अंतरराष्ट्रीय भ्रातृत्व भावनाया सुदृढ़ीकरणाय अस्य महत्वपूर्ण योगदानम् अस्ति। संस्कृत वाङ्मये मानवीय मूल्यानां संरक्षणार्थं, संवर्धनार्थं, सम्यक् विकासार्थं च अत्र अमूल्य सामग्री विद्यते। वसुधैव कुटुम्बकं, यत्र विश्वः भवत्येकनिडम् इत्यादीनि आदर्शवाक्यानि आदिकालतः अद्य पर्यन्तं विश्वस्य सम्मुखे विश्वव्यापिनः एकस्य कीर्तिमानं स्थापयन्ति। इयं भाषा एव वैश्वीकरणस्य संकल्पनां सर्वप्रथमं प्रस्तौति। संस्कृत भाषा भागीरथी प्राचीनकालतः अद्य अवति सतत रूपेण प्रवहमाना वर्तते। वर्तमाने काले अपि बहुभिः जनैः दैनिक जीवने अस्य भाषाया प्रयोग क्रियते। छात्राः संस्कृत भाषायां निहित ज्ञानेन विज्ञानेन च परिचिता भूत्वा आत्मगौरवस्य अनुभवं कुर्युः। इति कारणतः उच्चतर विद्यालये पाठ्यक्रमे संस्कृत भाषाया अध्ययनार्थम् अवसरः कल्पते। उच्चतर माध्यमिक स्तरे संस्कृत भाषां पठित्वा छात्राः विश्वविद्यालयस्तरे प्रवर्तमानेषु पाठ्यक्रमेषु अध्ययनार्थम् अवसरं प्राप्तुं समर्था भविष्यन्ति। भारतीयस्य आध्यात्मिक साहित्यस्य पारायणे वैज्ञानिक चिंतने सक्ता भविष्यन्ति। संस्कृत वाङ्मये निहित विशिष्ट ज्ञान संपदया परिचिता भूत्वा गौरवम् अनुभविष्यन्ति। एषः पाठ्यक्रमः नैतिक दर्शनानां स्थापनायाम् अपि च संपूर्ण व्यक्तित्व विकासार्थं च सहायकः भविष्यति इति आशास्यते। संस्कृत अध्ययनं निसंशयं व्यवसाय प्राप्तौ अपि सहायकं भवति एव। विशेषतः विधिशास्त्रे, दर्शनशास्त्रे, पुरातत्वशास्त्रे अपि च समानान्तरवैज्ञानिकशास्त्रेषु अध्ययनसौविध्यं जर्मन्, रशियन्, फ्रेञ्चादि वैदेशिकभाषासु प्रचलितपाठ्यक्रमेषु प्रवेशः। संस्कृतभाषायाः अध्ययनेन दूरदर्शन, आकाशवाण्यादि सञ्चारमाध्यमेषु समाचार सम्पादकपदे, समाचारवाचकपदे नियुक्त्यर्थं चयने वर्यता। संस्कृतवाङ्मये विषयकप्रश्नानां समाधाने सौकर्यदक्षता च। राष्ट्रीय मुक्तविद्यालयी शिक्षासंस्थाने परिवेशार्थिनां रुचि अनुसारं आवश्यकता अनुसारं च एष संस्कृतभाषा पाठ्यक्रमः। पाठ्यचयनार्थं प्रस्तविता सामग्री प्रमुखतया गद्यं, पद्यं, नाटकं चेति त्रिधा भविष्यति। तत्र वेदोपनिषदं, रामायणं, महाभारतादि महाकाव्यानां लौकिक संस्कृत साहित्यस्य प्रमुख अंशानां च परिचय प्रदीयते। संस्कृतभाषायाम् अद्यापि साहित्यरचना भवति इति अनुभावयितुं समकालीन संस्कृतलेखकानां कृतिभ्यः अपि पद्यांशः प्रस्ताविताः। तत्र राष्ट्रीयपाठ्यचर्यायाः केन्द्रबिन्दूनां यथा जनसंख्याशिक्षणं, पर्यावरणसंरक्षणं, बालिकाशिक्षा, नारीसशक्तिकरणं, जीवनकौशलानि, राष्ट्रप्रेम, मानवमूल्यादीनां समावेशः क्रियते। पाठ्यविषयोऽयं भवतः ज्ञानं वर्धयात्, परीक्षासु साफल्यम् आवाहयतात्, रुचिं वर्धयात्, मनोरथान् पूरयात् इति कामये। अस्य पाठ्यक्रमस्य अध्येतारो धन्या भवन्तु, सफला भवन्तु, विद्वांसो भवन्तु, देशभक्ता भवन्तु, समाजसेवका भवन्तु इति अतिहार्दः सदिच्छा अस्माकं। नमस्ते शिक्षार्थिनः।